ಮಿತ್ರರೇ, ತಾಳಮದ್ದಲೆ ಒಂದು ಯಕ್ಷಗಾನದ ಪ್ರಕಾರವಾದರೂ ತುಂಬ ಅಪರೂಪದ ಕಲೆ. ಮಾತುಗಳೇ ಪ್ರಧಾನವಾಗಿರುವಂತಹ, ಜ್ಞಾನವೇ ಪ್ರಧಾನವಾಗಿರುವಂತಹ ಈ ಅಂಶ ಹೊಂದಿರುವ ಈ ತಾಳಮದ್ದಲೆ, ಸಂಸ್ಕೃತದಲ್ಲಿ ಈ ತಾಳಮದ್ದಲೆಯ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೀವು ಈ ವಿಡಿಯೋದಲ್ಲಿ ನೋಡಿ ನಿಮ್ಮ ಅನಿಸಿಕೆ ಅಭಿಪ್ರಾಯಗಳನ್ನು ತಪ್ಪದೆ ಕಾಮೆಂಟ್ ಬಾಕ್ಸ್ನಲ್ಲಿ ಹಾಕಿ, ಲೈಕ್ ಮಾಡಿ, ಶೇರ್ ಮಾಡಿ. इदानीं राजा तावत् सैन्यं दुर्गः कोशः अमात्यः मित्रम् इत्यादि सप्ताङ्गपरिशोभाकरः भवेत्. परन्तु इदानीं भवान् शल्यभूपालः कथम् अष्टाङ्गहृदयः भवेत्? अस्तु, तद्दिने हस्ते स्थितं हयप्रगृहम् अधः निक्षेपितं सः एव विशेषः. अन्यस्मिन् हस्ते स्थितं वेत्रमपि अधः निक्षेपितम् इदम् अतीव विशेषः. भवादृशाः वयोवृद्धाः अकस्मात् सम्मुखे भवन्ति तदा गौरवं देयम्. उपेक्षां न कुर्यात्. यदि कुर्यात् आयुर्विद्या यशोबलानि नष्टानि. भो शल्यभूपा, प्रणामः. अर्जुन क्षुदितव्याघ्रः योद्धुं कातरः अस्ति. स्मरये न तु शिक्षये. भवदीयपक्षे स्थितोऽपि ययोस्तु पाण्डवानाम् इति प्रार्थयन्तः राजानः वीराः पराक्रमशालिनः भवदीयसैन्ये वर्तन्ते. दीयपक्षे स्थितोऽपि ययोस्तु पाण्डवानाम् इति प्रार्थयन्तः राजानः वीराः पराक्रमशालिनः भवदीयसैन्ये वर्तन्ते.
इदानीं राजा तावत् सैन्यं दुर्गः कोशः अमात्यः मित्रम् इत्यादि सप्ताङ्गपरिशोभाकरः भवेत्। परन्तु इदानीं भवान् शल्यभूपाल कथम् अष्टाङ्गहृदयः भवेत्? अस्तु। ಮಿತ್ರರೇ, ಸಂಸ್ಕೃತ ಭಾಷೆಯಲ್ಲಿ ಈ ತಾಳಮದ್ದಲೆಯನ್ನು ನೋಡಿ ನಿಮಗೇನು ಅನಿಸುತ್ತದೆ? ನಿಮ್ಮ ಅನಿಸಿಕೆ ಅಭಿಪ್ರಾಯಗಳನ್ನು ತಪ್ಪದೇ ಕಮೆಂಟ್ ಬಾಕ್ಸ್ನಲ್ಲಿ ಹಾಕಿ. ಧನ್ಯವಾದಗಳು. ಥ್ಯಾಂಕ್ ಯು.